नमस्ते विघ्नराजाय भक्तानां विघ्नहारिणे अभक्तानां विशेषेण विघ्नकर्त्रे नमो नमः। आकाशाय च भूतानां मनसे चामरेषु ते बुद्धेरिन्द्रियवर्गेषु त्रिविधाय नमो नमः। देहानां बिन्दुरूपाय मोहरूपाय देहिनां तयोरभेदभावेषु बोधाय ते नमो नमः। सांख्याय वैविदेहानां संयोगानां निजात्मने चतुर्णां पञ्चमायैव सर्वत्र ते नमो नमः। नामरूपात्मकानां वै शक्तिरूपाय ते नमः। आत्मनां रवये तुभ्यं हेरम्बाय नमो नमः। आनन्दानां महाविष्णु रूपाय नेतिधारिणां शंकराय च सर्वेषां संयोगे गणपाय ते। कर्मणां कर्मयोगाय ज्ञानयोगाय जानतां समेषु समरूपाय लंबोदर नमोऽस्तु ते। स्वाधीनानां गणाध्यक्ष सहजाय नमो नमः। तेषां भेदभावेषु स्वानन्दाय च ते नमः। निर्मायिकस्वरूपाणां मयोगाय नमो नमः। योगानां योगरूपाय गणेशाय नमो नमः। शान्तियोग प्रदात्रे ते शान्तियोग मयाय च किं स्तौमि तत्र देवेश अतस्त्वां प्रणमाम्यहम्। ततस्तं गणनाथो वै जगात् भक्तमुत्तमं हर्षेण महता युक्तो हर्षयन् मुनिसत्तमम्। त्वया कृतं मदीयं यत् स्तोत्रं योगप्रदं भवे धर्मार्थकाममोक्षाणां दायकं प्रभविष्यति। वरं वरय मतस्त्वं दास्यामि भक्तियन्त्रितः त्वत्समो न भवेता
तत्वज्ञान प्रकाशकः। तस्य तद्वचनं श्रुत्वा कपिलस्तमुवाचः, त्वदीयामचलां भक्तिं देहि विघ्नेश मे पराम्। त्वदीयं भूषणं दैत्यो हुत्वा सद्यो जगामः, तश्चिन्तामणिं नाथ तं जित्वा मणिमानय। यदाहं त्वां स्मरिष्यामि तदात्मानं प्रदर्शय, एतदेव वरं पूर्णं देहि नाथ नमोऽस्तु ते। तस्य तद्वचनं श्रुत्वा हर्षयुक्तो गजाननः उवाच तं महाभक्तं प्रेमयुक्तं विशेषतः। त्वया यत् प्रार्थितं विष्णो तत्सर्वं प्रभविष्यति, तव पुत्रो भविष्यामि गणासुर वधाय च। इति श्रीमुद्गल पुराणे गजानन स्तोत्रं समाप्तम्। नमस्ते विघ्नराजाय भक्तानां विघ्नहारिणे, अभक्तानां विशेषेण विघ्नकर्त्रे नमो नमः। आकाशाय च भूतानां मनसे चामरेषु ते, बुद्धेरिन्द्रियवर्गेषु त्रिविधाय नमो नमः। देहानां बिन्दुरूपाय मोहरूपाय देहिनां, तयोरभेदभावेषु बोधाय ते नमो नमः। सांख्याय वैविदेहानां संयोगानां निजात्मने, चतुर्णां पञ्चमायैव सर्वत्र ते नमो नमः। नामरूपात्मकानां वै शक्तिरूपाय ते नमः, आत्मनां रवये तुभ्यं हेरम्बाय नमो नमः। आनन्दानां महाविष्णु रूपाय नेति धारिणां,
शंकराय च सर्वेषां संयोगे गणपायते। कर्मणां कर्मयोगाय ज्ञानयोगाय जानतां समेषु समरूपाय लंबोदर नमोस्तुते। स्वाधीनानां गणाध्यक्ष सहजाय नमो नमः। तेषां भेदभावेषु स्वानन्दाय च ते नमः। निर्मायिकस्वरूपाणां मयोगाय नमो नमः। योगानां योगरूपाय गणेशाय नमो नमः। शान्तियोग प्रदात्रे ते शान्तियोग मयाय च। किं स्तौमि तत्र देवेश अतस्त्वां प्रणमाम्यहम्। ततस्तं गणनाथो वै जगात् भक्तमुत्तमं हर्षेण महता युक्तो हर्षयन् मुनिसत्तमम्। त्वया कृतं मदीयं यत्स्तोत्रं योगप्रदं भवे धर्मार्थकाममोक्षाणां दायकं प्रभविष्यति। वरं वरय मतस्त्वं दास्यामि भक्तियन्त्रितः। त्वत्समो न भवेता तत्त्वज्ञानप्रकाशकः। तस्य तद्वचनं श्रुत्वा कपिलस्तमुवाचः त्वदीयामचलां भक्तिं देहि विघ्नेश मे पराम्। त्वदीयं भूषणं दैत्यो हृत्वा सद्यो जगांह। तश्चिन्तामणिं नाथ तं जित्वा मणिमानय। यदाहं त्वां स्मरिष्यामि तदात्मानं प्रदर्शय। एतदेव वरं पूर्णं देहि नाथ नमोस्तुते। तस्य तद्वचनं श्रुत्वा हर्षयुक्तो गजानन उवाच तं महाभक्तं प्रेमयुक्तं विशेषतः। त्वया यत्प्रार्थितं विष्णो तत्सर्वं प्रभविष्यति। तव पुत्रो भविष्यामि गणासुर वधाय च।
इति श्रीमुद्गल पुराणे गजानन स्तोत्रं समाप्तम्। नमस्ते विघ्नराजाय भक्तानां विघ्नहारिणे अभक्तानां विशेषेण विघ्नकर्त्रे नमो नमः। आकाशाय च भूतानां मनसे चामरेषु ते बुद्धेरिन्द्रियवर्गेषु त्रिविधाय नमो नमः। देहानां बिन्दुरूपाय मोहरूपाय देहिनां तयोरभेदभावेषु बोधाय ते नमो नमः। संख्याय वैविदेहानां संयोगानां निजात्मने चतुर्णां पञ्चमायैव सर्वत्र ते नमो नमः। नामरूपात्मकानां वै शक्तिरूपाय ते नमः। आत्मनां रवये तुभ्यं हेरम्बाय नमो नमः। आनन्दानां महाविष्णु रूपाय नेतिधारिणां शंकराय च सर्वेषां संयोगे गणपाय ते। कर्मणां कर्मयोगाय ज्ञानयोगाय जानतां समेषु समरूपाय लंबोदर नमोऽस्तु ते। स्वाधीनानां गणाध्यक्ष सहजाय नमो नमः। तेषां भेदभावेषु स्वानन्दाय च ते नमः। निर्मायिकस्वरूपाणां मयोगाय नमो नमः। योगानां योगरूपाय गणेशाय नमो नमः। शांति योग प्रदात्रे ते शांति योग मयाय च किं स्तौमि तत्र देवेश अतस्त्वां प्रणमाम्यहम्। ततस्तं गणनाथो वै जगात् भक्तमुत्तमं हर्षेण महता युक्तो हर्षयन् मुनिसत्तमम्।
मया कृतं मदीयं यत् स्तोत्रं योगप्रदं भवे धर्मार्थकाममोक्षाणां दायकं प्रभविष्यति। वरं वरय मतस्त्वं दास्यामि भक्तियन्त्रितः त्वत्समो न भवेता तत्त्वज्ञानप्रकाशकः। तस्य तद्वचनं श्रुत्वा कपिलस्तमुवाचः त्वदीयामचलां भक्तिं देहि विघ्नेश मे पराम्। त्वदीयं भूषणं दैत्यो हुत्वा सद्यो जगामः तश्चिन्तामणिं नाथ तं जित्वा मणिमानय। यदाहं त्वां स्मरिष्यामि तदात्मानं प्रदर्शय एतदेव वरं पूर्णं देहि नाथ नमोऽस्तु ते। तस्य तद्वचनं श्रुत्वा हर्षयुक्तो गजाननः उवाच तं महाभक्तं प्रेमयुक्तं विशेषतः। त्वया यत् प्रार्थितं विष्णो तत्सर्वं प्रभविष्यति तव पुत्रो भविष्यामि गणासुर वधाय च। इति श्रीमुद्गल पुराणे गजानन स्तोत्रं समाप्तम्। नमस्ते विघ्नराजाय भक्तानां विघ्नहारिणे अभक्तानां विशेषेण विघ्नकर्त्रे नमो नमः। आकाशाय च भूतानां मनसे चामरेषु ते बुद्धेरिन्द्रियवर्गेषु त्रिविधाय नमो नमः। देहानां बिन्दुरूपाय मोहरूपाय देहिनां तयोरभेदभावेषु बोधाय ते नमो नमः। संख्याय वैविदेहानां संयोगानां निजात्मने चतुर्णां पञ्चमायैव सर्वत्र ते नमो नमः।
नाम रूपात्मकानां वै शक्तिरूपाय ते नमः आत्मनां रवये तुभ्यं हेरम्बाय नमो नमः। आनन्दानां महाविष्णु रूपाय नेति धारिणां शंकराय च सर्वेषां संयोगे गणपाय ते। कर्मणां कर्मयोगाय ज्ञानयोगाय जानतां समेषु समरूपाय लंबोदर नमोस्तु ते। स्वाधीनानां गणाध्यक्ष सहजाय नमो नमः तेषां भेदभावेषु स्वानन्दाय च ते नमः। निर्मायिकस्वरूपाणां मयोगाय नमो नमः योगानां योगरूपाय गणेशाय नमो नमः। शांति योग प्रदात्रे ते शांति योग मयाय च किं स्तौमि तत्र देवेश अतस्त्वां प्रणमाम्यहम्। ततस्तं गणनाथो वै जगात् भक्तमुत्तमं हर्षेण महता युक्तो हर्षयन् मुनिसत्तमम्। त्वया कृतं मदीयं यत् स्तोत्रं योगप्रदं भवे धर्मार्थकाममोक्षाणां दायकं प्रभविष्यति। वरं वरय मतस्त्वं दास्यामि भक्तियन्त्रितः त्वत्समो न भवेता तत्वज्ञान प्रकाशकः। तस्य तद्वचनं श्रुत्वा कपिलस्तमुवाचः त्वदीयामचलां भक्तिं देहि विघ्नेश मे पराम्। त्वदीयं भूषणं दैत्यो हृत्वा सद्यो जगामः तश्चिन्तामणिं नाथ तं जित्वा मणिमानय। यदाहं त्वां स्मरिष्यामि तदात्मानं प्रदर्शय एतदेव वरं पूर्णं देहि नाथ नमोऽस्तु ते। तस्य तद्वचनं श्रुत्वा हर्षयुक्तो गजानन उवाच तं महाभक्तं
प्रेमयुक्तं विशेषतः त्वया यत् प्रार्थितं विष्णु तत्सर्वं प्रभविष्यति तव पुत्रो भविष्यामि गणासुर वधाय च इति श्रीमुद्गल पुराणे गजानन स्तोत्रं समाप्तम्। नमस्ते विघ्नराजाय भक्तानां विघ्नहारिणे अभक्तानां विशेषेण विघ्नकर्त्रे नमो नमः। आकाशाय च भूतानां मनसे चामरेषु ते बुद्धेरिन्द्रियवर्गेषु त्रिविधाय नमो नमः। देहानां बिन्दुरूपाय मोहरूपाय देहिनां तयोरभेदभावेषु बोधाय ते नमो नमः। संख्याय वै विदेहानां संयोगानां निजात्मने चतुर्णां पञ्चमायैव सर्वत्र ते नमो नमः। नामरूपात्मकानां वै शक्तिरूपाय ते नमः। आत्मनां रवये तुभ्यं हेरम्बाय नमो नमः। आनन्दानां महाविष्णु रूपाय नेतिधारिणां शंकराय च सर्वेषां संयोगे गणपाय ते। कर्मणां कर्मयोगाय ज्ञानयोगाय जानतां समेषु समरूपाय लंबोदर नमोऽस्तु ते। स्वाधीनानां गणाध्यक्ष सहजाय नमो नमः। तेषां भेदभावेषु स्वानन्दाय च ते नमः। निर्मायिकस्वरूपाणां मयोगाय नमो नमः। योगानां योगरूपाय गणेशाय नमो नमः। शान्तियोग प्रदात्रे ते शान्तियोग मयाय च
किं स्तौमि तत्र देवेश अतस्त्वां प्रणमाम्यहम्। ततस्तं गणनाथो वै जगात् भक्तमुत्तमम् हर्षेण महता युक्तो हर्षयन् मुनिसत्तमम्। त्वया कृतं मदीयं यत् स्तोत्रं योगप्रदं भवे धर्मार्थकाममोक्षाणां दायकं प्रभविष्यति। वरं वरय मतस्त्वं दास्यामि भक्तियन्त्रितः त्वत्समो न भवेता तत्त्वज्ञानप्रकाशकः। तस्य तद्वचनं श्रुत्वा कपिलस्तमुवाचः त्वदीयामचलां भक्तिं देहि विघ्नेश मे पराम्। त्वदीयं भूषणं दैत्यो हृत्वा सद्यो जगांह तश्चिन्तामणिं नाथ तं जित्वा मणिमानय। यदाहं त्वां स्मरिष्यामि तदात्मानं प्रदर्शय एतदेव वरं पूर्णं देहि नाथ नमोऽस्तु ते। तस्य तद्वचनं श्रुत्वा हर्षयुक्तो गजाननः उवाच तं महाभक्तं प्रेमयुक्तं विशेषतः। त्वया यत् प्रार्थितं विष्णो तत्सर्वं प्रभविष्यति तव पुत्रो भविष्यामि गणासुर वधाय च। इति श्रीमुद्गल पुराणे गजानन स्तोत्रं समाप्तम्। नमस्ते विघ्नराजाय भक्तानां विघ्नहारिणे अभक्तानां विशेषेण विघ्नकर्त्रे नमो नमः। आकाशाय च भूतानां मनसे चामरेषु ते बुद्धेरिन्द्रियवर्गेषु त्रिविधाय नमो नमः। देहानां बिन्दुरूपाय
मोहरूपाय देहिनां तयोरभेदभावेषु बोधाय ते नमो नमः। सांख्याय वैविदेहानां संयोगानां निजात्मने चतुर्णां पंचमायैव सर्वत्र ते नमो नमः। नामरूपात्मकानां वै शक्तिरूपाय ते नमः। आत्मनां रवये तुभ्यं हेरम्बाय नमो नमः। आनन्दानां महाविष्णु रूपाय नेतिधारिणां शंकराय च सर्वेषां संयोगे गणपाय ते। कर्मणां कर्मयोगाय ज्ञानयोगाय जानतां समेषु समरूपाय लंबोदर नमोऽस्तु ते। स्वाधीनानां गणाध्यक्ष सहजाय नमो नमः। तेषां भेदभावेषु स्वानन्दाय च ते नमः। निर्मायिकस्वरूपाणां मयोगाय नमो नमः। योगानां योगरूपाय गणेशाय नमो नमः। शान्तियोग प्रदात्रे ते शान्तियोग मयाय च किं स्तौमि तत्र देवेश अतस्त्वां प्रणमाम्यहम्। ततस्तं गणनाथो वै जगात् भक्तमुत्तमं हर्षेण महता युक्तो हर्षयन् मुनिसत्तमम्। त्वया कृतं मदीयं यत् स्तोत्रं योगप्रदं भवे धर्मार्थकाममोक्षाणां दायकं प्रभविष्यति। वरं वरय मतस्त्वं दास्यामि भक्तियन्त्रितः त्वत्समो न भवेता तत्त्वज्ञानप्रकाशकः। तस्य तद्वचनं श्रुत्वा कपिलस्तमुवाचः त्वदीयामचलां भक्तिं देहि विघ्नेश मे पराम्। त्वदीयं भूषणं दैत्यो हृत्वा सद्यो जगामः तश्चिन्तामणिं नाथ तं जित्वा मणिमानय।
यदाहं त्वां स्मरिष्यामि तदात्मानं प्रदर्शय एतदेव वरं पूर्णं देहि नाथ नमोऽस्तु ते। तस्य तद्वचनं श्रुत्वा हर्षयुक्तो गजानन उवाच तं महाभक्तं प्रेमयुक्तं विशेषतः। त्वया यत् प्रार्थितं विष्णु तत्सर्वं प्रभविष्यति तव पुत्रो भविष्यामि गणासुर वधाय च। इति श्रीमुद्गल पुराणे गजानन स्तोत्रं समाप्तम्। नमस्ते विघ्नराजाय भक्तानां विघ्नहारिणे अभक्तानां विशेषेण विघ्नकर्त्रे नमो नमः। आकाशाय च भूतानां मनसे चामरेषु ते बुद्धेरिन्द्रियवर्गेषु त्रिविधाय नमो नमः। देहानां बिन्दुरूपाय मोहरूपाय देहिनां तयोरभेदभावेषु बोधाय ते नमो नमः। सांख्याय वैविदेहानां संयोगानां निजात्मने चतुर्णां पञ्चमायैव सर्वत्र ते नमो नमः। नामरूपात्मकानां वै शक्तिरूपाय ते नमः। आत्मनां रवये तुभ्यं हेरम्बाय नमो नमः। आनन्दानां महाविष्णु रूपाय नेतिधारिणां शंकराय च सर्वेषां संयोगे गणपाय ते। कर्मणां कर्मयोगाय ज्ञानयोगाय जानतां समेषु समरूपाय लंबोदर नमोऽस्तु ते। स्वाधीनानां गणाध्यक्ष सहजाय नमो नमः। तेषां भेदभावेषु स्वानन्दाय च ते नमः।
निर्मायिकस्वरूपाणां मयोगाय नमो नमः। योगानां योगरूपाय गणेशाय नमो नमः। शांति योग प्रदात्रे ते शांति योग मयाय च, किं स्तौमि तत्र देवेश, अतस्त्वां प्रणमाम्यहम्। ततस्तं गणनाथो वै जगात् भक्तमुत्तमं, हर्षेण महता युक्तो हर्षयन् मुनिसत्तमम्। त्वया कृतं मदीयं यत्स्तोत्रं योगप्रदं भवे, धर्मार्थकाममोक्षाणां दायकं प्रभविष्यति। वरं वरय मतस्त्वं, दास्यामि भक्तियन्त्रितः, त्वत्समो न भवेता तत्वज्ञान प्रकाशकः। तस्य तद्वचनं श्रुत्वा कपिलस्तमुवाचः, त्वदीयामचलां भक्तिं देहि विघ्नेश मे पराम्। त्वदीयं भूषणं दैत्यो हृत्वा सद्यो जगांह, तश्चिन्तामणिं नाथ तं जित्वा मणिमानय। यदाहं त्वां स्मरिष्यामि तदात्मानं प्रदर्शय, एतदेव वरं पूर्णं देहि नाथ नमोऽस्तु ते। तस्य तद्वचनं श्रुत्वा हर्षयुक्तो गजानन उवाच तं महाभक्तं प्रेमयुक्तं विशेषतः। त्वया यत्प्रार्थितं विष्णो तत्सर्वं प्रभविष्यति, तव पुत्रो भविष्यामि गणासुर वधाय च। इति श्रीमुद्गल पुराणे गजानन स्तोत्रं समाप्तम्। नमस्ते विघ्नराजाय भक्तानां विघ्नहारिणे, अभक्तानां विशेषेण विघ्नकर्त्रे नमो नमः।
आकाशाय च भूतानां मनसे चामरेषु ते बुद्धेरिन्द्रियवर्गेषु त्रिविधाय नमो नमः। देहानां बिन्दुरूपाय मोहरूपाय देहिनां तयोरभेदभावेषु बोधाय ते नमो नमः। सांख्याय वै विदेहानां संयोगानां निजात्मने चतुर्णां पञ्चमायैव सर्वत्र ते नमो नमः। नामरूपात्मकानां वै शक्तिरूपाय ते नमः। आत्मनां रवये तुभ्यं हेरम्बाय नमो नमः। आनन्दानां महाविष्णु रूपाय नेतिधारिणां शंकराय च सर्वेषां संयोगे गणपाय ते। कर्मणां कर्मयोगाय ज्ञानयोगाय जानतां समेषु समरूपाय लंबोदर नमोऽस्तु ते। स्वाधीनानां गणाध्यक्ष सहजाय नमो नमः। तेषां भेदभावेषु स्वानन्दाय च ते नमः। निर्मायिकस्वरूपाणां मयोगाय नमो नमः। योगानां योगरूपाय गणेशाय नमो नमः। शान्तियोग प्रदात्रे ते शान्तियोग मयाय च किं स्तौमि तत्र देवेश अतस्त्वां प्रणमाम्यहम्। ततस्तं गणनाथो वै जगात् भक्तमुत्तमं हर्षेण महता युक्तो हर्षयन् मुनिसत्तमम्। त्वया कृतं मदीयं यत्स्तोत्रं योगप्रदं भवे धर्मार्थकाममोक्षाणां दायकं प्रभविष्यति। वरं वरय मतस्त्वं दास्यामि भक्तियन्त्रितः त्वत्समो न भवेता तत्त्वज्ञानप्रकाशकः। तस्य तद्वचनं श्रुत्वा कपिलस्तमुवाचः त्वदीयामचलां भक्तिं
देहि विघ्नेश मे पराम। त्वदीयं भूषणं दैत्यो हुत्वा सद्यो जगामः तश्चिन्तामणिं नाथ तं जित्वा मणिमानय। यदाहं त्वां स्मरिष्यामि तदात्मानं प्रदर्शय एतदेव वरं पूर्णं देहि नाथ नमोऽस्तु ते। तस्य तद्वचनं श्रुत्वा हर्षयुक्तो गजाननः उवाच तं महाभक्तं प्रेमयुक्तं विशेषतः। त्वया यत् प्रार्थितं विष्णो तत्सर्वं प्रभविष्यति तव पुत्रो भविष्यामि गणासुर वधाय च। इति श्रीमुद्गल पुराणे गजानन स्तोत्रं समाप्तम्।